संस्कृत भाषा शिक्षण में आपका स्वागत है। पूर्व पाठ में हमने आरंभे, अंते इन शब्दों के बारे में जानकारी प्राप्त किया। अब हम पहले इन शब्दों का पुनरावृत्ति करेंगे। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे सर्वेषामपि स्वागतम्। पूर्वतनपाठे वयम् इतोपि इत्यस्य प्रयोगं ज्ञातवन्तः। इदानीं तस्यैव पुनस्मरणं कुर्मः। मम पुत्रः भोजनं कृतवान्, अहम् इतोपि न कृतवती। मम पुत्रः दूरदर्शनं दृष्टवान्, अहं न दृष्टवती। अहं भगवद्गीतायाः श्लोकं ज्ञातवती, इतोपि तस्य अर्थं न ज्ञातवती। अहं काशीनगरं दृष्टवती, इतोपि कन्याकुमारीं न दृष्टवती। ज्ञातं वा? इदानीं भवन्तः अपि एतादृशवाक्यानि वदन्तु, इतोपि इति उपयुज्य। अस्तु, वदतु। अहं कर्णाटकराज्यं दृष्टवान्, इतोपि केरळराज्यं न दृष्टवान्। समीचीनम्। अहं श्लोकं ज्ञातवान्, इतोपि मन्त्रं न ज्ञातवान्। समीचीनम्। अहं लेखनीम् आनीतवान्, इतोपि न लिखितवान्। समीचीनम्। अहं मृगालयं दृष्टवान्, इतोपि ग्रन्थालयं न दृष्टवान्। समीचीनम्। अहं फलरसं पीतवान्, इतोपि पायसं न पीतवान्। उत्तमम्। भवान्? अहं क्रिकेट् क्रीडितवान्, इतोपि पादकन्दुकं न क्रीडितवान्। उत्तमम्। अनन्तरं के वदन्ति? अहं चित्रगीतं श्रुतवती, इतोपि भावगीतं न श्रुतवती। समीचीनम्। भवती वदतु। अहं भरतनाट्यं ज्ञातवती, इतोपि ओडिसी नृत्यं न ज्ञातवती। उत्तमम्। अहं हिन्दुस्तानी सङ्गीतं ज्ञातवती, इतोपि कर्णाटकसङ्गीतं न ज्ञातवती। समीचीनम्। भवती वदतु। अहं पाठं पठितवती, इतोपि पद्यं न पठितवती। अहं मैसूरुनगरं दृष्टवती, इतोपि कलकत्तानगरं न दृष्टवती। समीचीनम्। अहं द्राक्षीफलं खादितवती, द्राक्षाफलं खादितवती। द्राक्षाफलं खादितवती, इतोपि आम्रफलं न खादितवती। समीचीनम्। अहं काव्यं लिखितवती, इतोपि कथां न लिखितवती। कथां न लिखितवती। उत्तमम्। इदानीम् आरम्भे, अन्ते इत्यनयोः अभ्यासं कुर्मः। सभायाः आरम्भे स्वागतगीतं भवति, सभायाः अन्ते वन्दनार्पणं भवति। मम गृहं मुख्यमार्गस्य आरम्भे अस्ति, वित्तकोशः मुख्यमार्गस्य अन्ते अस्ति। पुस्तकम् अस्ति, पुस्तकस्य आरम्भे प्रस्तावना इति भवति, पुस्तकस्य अन्ते समाप्तम् इति भवति। इदानीं भवन्तः अपि आरम्भे, अन्ते इत्यनयोः उपयोगं कृत्वा वाक्यानि वदन्तु। के वदन्ति? भवान् वदतु। कार्यक्रमस्य अन्ते वयं देशभक्तिगीतं गायामः। समीचीनम्। क्रीडाङ्गणस्य अन्ते नारिकेलवृक्षः अस्ति। वदतु। कार्यक्रमस्य अन्ते मङ्गलगीतं भवति। भवान् वदतु। विद्यालये आरम्भे प्रार्थनं गायामः। विद्यालये आरम्भे प्रार्थनं गायामः। प्रार्थनां गायामः। क्रीडायाः अन्ते पारितोषिकाणि वितरन्ति। समीचीनं। मम मित्रस्य गृहं राजाजीनगरस्य आरम्भे अस्ति। समीचीनं। भवती वदतु। सप्ताहस्य आरम्भे भानुवासरः, सप्ताहस्य अन्ते शनिवासरः। समीचीनं। दिनस्य आरम्भे अहं मम मातापितरौ प्रणमामि। मुख्यमार्गस्य अन्ते आपणः अस्ति। समीचीनं। भवती वदतु। वर्षस्य अन्ते जनवरी मासः भवति। वर्षस्य अन्ते भवति वा? वर्षस्य आरम्भे जनवरी मासः भवति। समीचीनं। भवती वदतु। भारतदेशस्य अन्ते इंदिरा पॉइंट अस्ति।
इन्दिरा पायिण्ट् अस्ति, समीचीनं। नाटकस्य आरम्भे नान्दीगीतं गायन्ति। समीचीनं। कार्यस्य आरम्भे विनायकं स्मरामः। अहं नृत्यस्य आरम्भे नटराजं नमामि। इदानीं नूतनमेकम् अंशं जानीमः। मम समीपे धनम् अस्ति चेत् आपणं गच्छामि, नो चेत् न गच्छामि। विद्युत् अस्ति चेत् दीपः ज्वलति, नो चेत् न ज्वलति। अहम् उपनेत्रं धरामि चेत् पठितुं शक्नोमि, नो चेत् न शक्नोमि। इदानीं चेत् नो चेत् इति शब्दस्य उपयोगं कृत्वा भवन्तः अपि वाक्यानि वदन्तु। इदानीम् अहं लिखामि, पश्यन्तु। इदानीम् अन्यमेकम् अभ्यासं कुर्मः। अहं वाक्यद्वयं वदामि, भवन्तः मध्ये चेत् योजयित्वा वाक्यानि वदन्तु। धनम् अस्ति ददातु, पुस्तकम् अस्ति पठतु, जलम् अस्ति पिबतु, फलम् अस्ति खादतु, भवान् श्रान्तः अस्ति निद्रां करोतु, सा आगच्छति एतत् ददातु, काशीं गच्छति गङ्गास्नानं करोतु, कन्याकुमारीं गच्छति सूर्यास्तं पश्यतु, शिशुः रोदनं करोति अम्बा आगच्छति, भवान् इच्छति नाटकं पश्यतु, वस्त्रम् अस्ति सीवनं कारयतु, इदानीम् अन्यमेकम् अभ्यासं कुर्मः। अहं वाक्यद्वयं वदामि, भवन्तः चेत् नो चेत् उपयुज्य तत्र वाक्यानि वदन्तु। अहम् एकं वाक्यं वदामि, इच्छा अस्ति चेत् भोजनं करोतु, नो चेत् मास्तु, धनम् अस्ति तद् ददातु, वस्त्रं ददातु। वदन्तु। समयः अस्ति आगच्छतु, तत्रैव भवतु। न्यूनमूल्यम् अस्ति क्रीणातु, त्यजतु, आवश्यकम् अस्ति स्वीकरोतु, तत्रैव स्थापयतु, इच्छति कार्यं करोतु, गच्छतु, विद्युत् अस्ति कार्यं कर्तुं शक्यते, न शक्यते, वाहनम् अस्ति तेन गच्छतु, पादाभ्यां गच्छतु, त्वरा अस्ति दूरभाषां करोतु, पत्रं लिखतु,
गच्छति धनं लभ्यते नास्ति सत्कार्यं करोति पुण्यं प्राप्नोति नास्ति अधिकारी अस्ति कार्यं कुर्वन्ति जल्पन्ति मनः अस्ति सः कार्यं करोति निद्रां करोति इदानीं भवन्तः चेत् नो चेत् उपयुज्य वाक्यानि वदन्तु के वदन्ति शान्तिम् इच्छति चेत् हिमालयं गच्छतु नो चेत् न गच्छतु समीचीनं लेखनी अस्ति चेत् लिखामि नो चेत् न लिखामि समीचीनं पुस्तकम् अस्ति चेत् पठामि नो चेत् न पठामि समीचीनं कन्दुकम् अस्ति चेत् क्रीडामि नो चेत् न क्रीडामि उत्तमं समयः अस्ति चेत् सः पठति नो चेत् न पठति उत्तमं धनम् अस्ति चेत् आभरणं क्रीणामि नो चेत् न क्रीणामि उत्तमं दूरदर्शने क्रीडा भवति चेत् अहं पश्यामि नो चेत् न पश्यामि उत्तमं संस्कृतपुस्तकम् अस्ति चेत् अहं पठामि नो चेत् आङ्ग्लभाषापुस्तकं पठामि उत्तमं वस्तु लघु चेत् अहं नयामि नो चेत् अहं न नयामि बालिकाः वदन्तु आहारः अस्ति चेत् वयं जीवामः नो चेत् न जीवामः समीचीनं वायुः अस्ति चेत् जनाः जीवन्ति नो चेत् न जीवन्ति भवती वदतु विद्युत् अस्ति चेत् अहं दूरदर्शनं पश्यामि नो चेत् न पश्यामि उत्तमं धनम् अस्ति चेत् वस्त्रं क्रीणामि नो चेत् न क्रीणामि उत्तमम् उत्तमं भवती वदतु जलम् अस्ति चेत् मीनाः जीवन्ति नो चेत् न जीवन्ति समीचीनम् आकाशवाणी अस्ति चेत् अहं गायनं शृणोमि नो चेत् दूरदर्शनं पश्यामि विद्यालयस्य अस्ति चेत् विरामः न गच्छामि नो चेत् गच्छामि विद्यालयः अस्ति चेत् अहं गच्छामि नो चेत् न गच्छामि पुनः वदतु विद्यालयः अस्ति चेत् अहं गच्छामि नो चेत् न गच्छामि समीचीनं भवती वदतु नाटकम् अस्ति चेत् अहं पश्यामि नो चेत् अहं न पश्यामि उत्तमम् उपनेत्रम् अस्ति चेत् अहं पश्यामि नो चेत् न पश्यामि चेत नो चेत तो नहीं तो इस अर्थ में इनका प्रयोग होता है। चेत यह एक अव्यय है। हमारे नित्य जीवन में इनका प्रयोग बहुत बार किया जाता है। अब हम आपको कई दृश्य दिखाएंगे जिनमें इनका प्रयोग बार बार किया गया है। एकं शब्दम् उच्चारयति चेत् मारयामि। सर्वं धनं ददातु ददातु नो चेत् एकं शब्दम् उच्चारयति चेत् मारयामि। सर्वं धनं ददातु नो चेत् अस्य मूल्यं किं भोः? 15 रूप्यकाणि। 15? मूल्यं बहु अधिकं भोः। नैव श्रीमन्, अल्पमेव। अहं 10 रूप्यकाणि ददामि। ददाति चेत् ददातु नो चेत् मास्तु। नैव भोः, 13 रूप्यकाणि ददाति चेत् ददामि नो चेत् नास्ति।
तथा चेत् मास्तु भोः। अस्तु भोः, 10 रूप्यकाणि एव ददातु। ददातु। सर्वे एवमेव वदन्ति चेत् वयं कथं जीवामः? त्रयोदश रूप्यकाणि ददाति चेत् ददामि, नो चेत् नास्ति। सर्वे एवमेव वदन्ति चेत् वयं कथं जीवामः? तथा चेत् मास्तु भोः। सर्वे पाकः सिद्धः वा? पाकशालायां किमपि नास्ति। भवान् वस्तूनि आनयति चेत् अद्य पाकं करोमि, नो चेत् अद्य उपवासः। अस्तु, आनयामि। भवान् वस्तूनि आनयति चेत् अद्य पाकं करोमि, नो चेत् अद्य उपवासः। नन्दिनी, भो नन्दिनी, किमर्थं तावद् उच्चैः आह्वयति? पश्यतु, किमपि आनीतवान् अस्मि। किम् आनीतवान्? भवती एव पश्यतु। अहो, मुद्गधान्यं, गुडः, एलापि अस्ति। एतत् सर्वं कथम् आनीतवान्? बहुकालात् आवयोः एका इच्छा आसीत् किल, पायसं कृत्वा खादनीयम् इति। अतः एव अद्य बहु परिश्रमेण 15 रूप्यकाणि सङ्गृह्य एतत् सर्वम् आनीतवान्। इदानीं भवती समीचीनं पायसं करोतु, आनन्देन खादावः। अस्तु, अहं पाकस्य आरम्भं करोमि। करोतु। पायसं सज्जं भोः। अत्रैव आनयतु। अत्रैव उपविश्य सम्यक् स्वीकुर्वः। पायसं बहु उष्णमस्ति। एलायाः सुगन्धः कथमस्ति? बहु रुचिकरमस्ति इति मन्ये। कोऽपि आगतवान् इति मन्ये। किं कुर्मः इदानीं? पायसं चषकद्वयपरिमितमेव अभवत्। अत्रापि तस्मै भागः दातव्यः भवति। भवानेव द्वारं न कीलितवान् एव। भोः महाशय, आगतवान् एव। किं कुर्मः इदानीं? भोः दुष्टे, मूर्खे। मां मूर्खा इति वदति वा? भवानेव दुष्टा। न केवलं दुष्टा, भवती शाकिनी, डाकिनी, राक्षसी। मां राक्षसी इति वदति वा? भवान् परममूर्खः। पतिं मां परममूर्खं वदति वा? यदि एवमेव वदति, पश्यतु किं करोमि इति। किं करोति भोः? किं करोमि वा? सम्यक् ताडयामि। ताडयतु, यदि धैर्यमस्ति। किमर्थं न ताडयामि? ताडयामि एव, पश्यतु। भगवान्, एषा दुष्टा मामद्य मारयति। अहो, असमये अस्थाने आगतं मया। अहं गच्छामि। अहो, कथमपि अतिथिः गतवान्। कथमस्ति मम उपायः? अहं सम्यक् ताडितवान् इव अभिनयं कृतवान्। अहं किं न्यूना वा? अहमपि रोदनं कृतवती इव अभिनयं कृतवती।
भवान् ताडितवानिव अभिनयं कृतवान् भवती रोदनं कृतवती वा अभिनयं कृतवती अहम् अपि धावितवान् इव अभिनयं कृतवान् अहम् अत्रैव अस्मि वयम् इदानीमेकं सुभाषितं शृणुमः। उदकं चतुर्थी च सूनृता एतान्यपि सतां गेः नोच्छिद्यन्ते कदाचन उदकं चतुर्थी च सूनृता एतान्यपि सतां गेः नोच्छिद्यन्ते कदाचन एतस्य श्लोकस्य अर्थः एवमस्ति। सत्पुरुषाणां गृहं कीदृशं भवति इति अस्मिन् श्लोके वर्णितमस्ति। तृणानि इत्युक्ते उपवेशनकटः, भूमिः नाम उपवेष्टुं स्थलम्, उदकम् इत्युक्ते पातुं जलं, सूनृता वाक् इत्युक्ते मधुरं वचनम्। एतानि चत्वारि सत्पुरुषाणां गृहे सर्वदा भवन्ति इति भावः। इदानीम् एकां कथां वदामि, सर्वेपि सावधानेन शृण्वन्तु। रामायणस्य कालः रामः रावणं हतवान्, अनन्तरम् अयोध्यां प्रति आगतवान्। इदानीं तत्र राज्याभिषेकः प्रचलति। श्रीरामः सर्वेषां कृते पारितोषकं दत्तवान्। एकैकः अपि यत्किञ्चित् उपायनं प्राप्तवान् एव। इदानीम् आञ्जनेयस्य पर्यायः आगतः। श्रीरामस्य पार्श्वे सीता आसीत् किल, सा आञ्जनेयाय मणिहारं दत्तवती। आञ्जनेयः मणिहारं स्वीकृतवान्, बहिः गतवान्। आञ्जनेयः बहिर्गत्वा एकं वृक्षम् आरुह्य उपविष्टवान्। एवमेव एकैकमपि मणिं दष्ट्वा परीक्ष्य अधः क्षिप्तवान्। इदानीम् एतत् सर्वम् एकः नागरिकः मार्गे गच्छन् दृष्टवान्। सः आञ्जनेयं पृष्टवान्, भो आञ्जनेय, किमिदं भवान् करोति? नागरिकः पुनः पृच्छति, किमिदं? मणिहारं स्वीकृत्य एकैकं मणिं दशति, अनन्तरम् अधः क्षिपति। किमर्थम् एवं करोति इति। तदानीम् आञ्जनेयः वदति, अहं मणिपरीक्षां करोमि। एवं किमर्थम् इति नागरिकः पृष्टवान्। आञ्जनेयः वदति, यत्र श्रीरामः न भवति तेन मणिना मम किं प्रयोजनं? सर्वे मणयः परीक्षिताः, कुत्रापि श्रीरामः नास्ति, अतः अहं क्षिपामि इति सः आञ्जनेयः उक्तवान्। सर्वत्र श्रीरामस्य अन्वेषणं करोति किल भवान्, किं भवतः शरीरे श्रीरामः अस्ति इति नागरिकः पृष्टवान्। तदा आञ्जनेयः वदति, आं, किमर्थं नास्ति, पश्यतु इति स्वस्य उरसः भेदनं कृतवान्। तत्र श्रीरामः सीतया सह हसन् आसीत्। तदा श्रीरामः तत्र आविर्भूतः। भो आञ्जनेय, भवतः अभिमानेन अहं तुष्टः अस्मि इति आशिष तम् अनुगृहीतवान्। कथायाः अर्थं ज्ञातवन्तः वा? धन्यवादः। नमो नमः। इसके साथ ही यह पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे।
तब तक के लिए धन्यवाद।